ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಇವತ್ತು ಶ್ರಾವಣ ಮಾಸದ ಕೊನೆಯ ಗುರುವಾರ. ಈ ವಿಶೇಷ ಹಾಗೂ ಶಕ್ತಿಶಾಲಿ ದಿನ ನಾವು ಗುರು ದತ್ತಾತ್ರೇಯರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ. ಈ ಗುರುವಾರದ ಇನ್ನೊಂದು ವಿಶೇಷತೆ ಎಂದರೆ ಇವತ್ತು ಗುರುವಾರದ ದಿನ ಪುಷ್ಯ ನಕ್ಷತ್ರ ಬಂದಿದೆ. ಇದನ್ನು ಗುರುಪುಷ್ಯ ಯೋಗ ಎಂದು ಕೂಡ ಕರೆಯಲಾಗುತ್ತದೆ. ನಾವು ಈ ವಿಡಿಯೋದಲ್ಲಿ ಪಾರಾಯಣ ಮಾಡಿದ ಮಂತ್ರವನ್ನು ಶ್ರೀ ವಾಸುದೇವಾನಂದ ಸರಸ್ವತಿಯವರು ಬರೆದಿರುವುದು. ಇದು ಗುರು ದತ್ತಾತ್ರೇಯ ಪಾದುಕಾ ಮಂತ್ರ ಮತ್ತು ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಂಜೆ ತಲಾ 108 ಬಾರಿ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ತಾಪತ್ರಯಗಳೆಲ್ಲ ತ್ವರಿತವಾಗಿ ಅಂದರೆ ಅತಿ ಶೀಘ್ರದಲ್ಲಿ ನಾಶವಾಗುತ್ತವೆ. ಆನಂದಮಯ ಜೀವನ ದೊರೆಯುತ್ತದೆ. ಜೀವನದಲ್ಲಿ ಸುಖದ ಕೊರತೆ ಬರುವುದಿಲ್ಲ ಮತ್ತು ಸಂಕಟಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಗಂಟಲಿನಲ್ಲಿ ಕಫ ಕಟ್ಟಿದ್ದರೆ ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. ಒಂದು ಸಣ್ಣ ತುಂಡು ಹಸಿ ಶುಂಠಿಯನ್ನು ತೆಗೆದುಕೊಳ್ಳಿ. ಇದಕ್ಕೆ 5 ಪುದೀನಾ ಎಲೆಗಳನ್ನು ಸೇರಿಸಿ ಚೆನ್ನಾಗಿ ಜಜ್ಜಿ ಕಲ್ಕ ಅಂದರೆ ಪೇಸ್ಟ್ ಅನ್ನು ತಯಾರಿಸಿಕೊಳ್ಳಿ. ಜಜ್ಜಲು ಆಗದಿದ್ದರೆ ಮಿಕ್ಸಿಯಲ್ಲಿ ಪೇಸ್ಟ್ ಅನ್ನು ತಯಾರಿಸಬಹುದು. ನಂತರ ಈ ಪೇಸ್ಟ್ ಅನ್ನು ಕುತ್ತಿಗೆಗೆ ಲೇಪಿಸಿ. ಲೇಪಿಸಿದ 20 ರಿಂದ 25 ನಿಮಿಷಗಳ ನಂತರ ಲೇಪವನ್ನು ತೆಗೆಯಿರಿ. ಹೀಗೆ ಮಾಡುವುದರಿಂದ ಗಂಟಲಿನಲ್ಲಿ ಕಟ್ಟಿದ ಕಫ ಕರಗುತ್ತದೆ. ಈ ರೀತಿ 4 ರಿಂದ 5 ದಿನಗಳ ಕಾಲ ಮಾಡಿದರೆ ಉತ್ತಮ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ನಮೋ ದತ್ತ ಗುರುಗಳೇ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ. ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ನಮಾಮಿ ಗುರುಮೂರ್ತೆ ತಂ ತಾಪತ್ರಯಹರಂ ಹರಿಂ ಆನಂದಮಯಮಾತ್ಮಾನಂ ನವಭಕ್ತ್ಯಾ ಸುಖಪ್ರದಂ. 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 ನಮಾಮಿ ಗುರುಮೂರ್ತೆ ತಂ ತಾಪತ್ರಯಹರಂ ಹರಿಂ
आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् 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 आनन्दमयमात्मानं नवभक्त्या सुखप्रदम्
नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम्
आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम्
नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम्
आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम् नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदम्